Namaskaram. My name is Senia. I'm the little five Shubhashitas. Pinde pinde matak binna. Kunde kunde navam payah. Jatav jatav nava charah. Nava vani mukhe mukhe. Ena kena prakarena isya kasyapi dehinah. Santosham janeya pragnah. तदेवेश्वर पूजनम् भोगक्षेमाय राष्ट्रस्य सभ्यतायाच संस्कृतेः नैवान्य विद्यते पन्ताः लोकसंगठनं विना यवनं धनसंभक्तिः प्रभुत्वं अविवेकिता एकैकव प्रणत्ताय किमु यत्तच्च तुष्टयम् रामायणं महाकाव्यं महाभारत एव च विश्व विख्याते संस्कृतस्य महानिधि धन्यवाद।